मणिनूपुराय हेमाङ्गदायै भुजगाङ्गदाय नमः शिवाय च नमः शिवाय विशालनीलोत्पललोचनाय विकासितं केरुहलोचनाय समेक्षणाय विषमेक्षणाय नमः शिवाय च नमः शिवाय मन्दारमाला कलितालकायै कपालमालाङ्कितकन्धराय दिव्याम्बरायै च दिगम्बराय नमः शिवाय च नमः शिवाय प्रभाताम्रजटाधराय गिरीश्वरायै निखिलेश्वराय नमः शिवाय च नमः शिवाय प्रपञ्च सृष्ट्युन्मुखलासिकायै समस्त संहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवाय च नमः शिवाय प्रदीप्तरत्नोज्ज्वलकुण्डलायै पुरन्महापन्नगभूषणाय शिवान्वितायै च शिवान्विताय नमः शिवाय च नमः शिवाय तत्पठेदष्टकमिष्टदम्यो भक्त्या समान्यो दीर्घजीवी प्राप्नोति सौभाग्यमनन्तकालं भूयात् सदा तस्य समस्तसिद्धिः థ్యాంక్ యూ వెరీ మచ్. ఒకసారి అందరూ అలాగే ఉండండి ప్లీజ్. ఇంకో రెండు నువ్వు ఆడబెట్టుకో అంటే నువ్వు ముచ్చట పెడతావు. ఫోన్ ఇచ్చేసి అక్కడే ఉండవు. సీనియర్ కేటగిరీలో